अचिन्त्या व्यक्तरूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम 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 श्री राम जय जय राम श्री राम जय राम जय जय राम श्री राम जय जय राम श्री राम जय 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 जय राम श्री राम जय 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 राम जय जय राम। पुतमन जी कुछ इशारा किया हमने? नहीं गुरु जी। अभिभौमित्राणि अस्माकं चर्चा यत्र चलति तत्र सूर्य सिद्धान्तस्य स्पष्टाधिकारे अस्माभिः यद् हयसन्धिने पठितम् अधीतं तद् क्रान्तेः प्रयोगः अपि अधीतं। तर्हि मन्दपरिध्यंशाः के भवन्ति तेषां विषये अपि किञ्चित् पठितम्। तदा मन्दपरिध्यंशाः के इति तु अस्माभिः हयसन्धिने श्रुतं। यदि कथं भवति मन्दपरिध्यंशाः तद्विषयकम् इतोपि किञ्चित् अपेक्षितं वर्तते। सर्वादौ एकवारं मानानि यथा उपदिष्टानि वर्तन्ते तेषां मानानां श्रवणं कुर्मः तदनन्तरमेव अग्रे चलामः। तर्हि अस्माभिः यद् अधीतं तत्र मध्यमस्पष्टगरयोः अन्तरमस्ति इति अस्माभिः श्रुतम्। मध्यमगरः कः स्पष्टगरः कः? सर्वादौ प्रश्नः मध्यमगरः कः स्पष्टगरः कः? ध्यानेन श्रोतव्यम्। मध्यमगरः भवति आहारगणद्वारा साधितग्रह मध्यमगरः भवति। आहारगणसृष्ट्यादितः अद्यावधिपर्यन्तं सावन्दिनानां संख्या भवति आहारगणद्वारा तद्राशिकनुपातेन मध्यमग्रहस्य साधनं कृतम्। यदा मध्यमग्रहः अस्ति तदा तत्र मध्यमग्रहः स्पष्टग्रहः नास्ति। किमर्थं? गणितद्वारा आहारगण अनुपातेन आनीतः साधितः कृतः ग्रहः भवति मध्यमग्रहः। स्पष्टग्रहः कः? स्पष्टग्रहः भवति चक्षुभ्याम यद्दृश्यते आंखों से भैया जो दिखे वही स्पष्ट ग्रह है। आंखों से क्या दिखे? सूर्य दिखे, चंद्र दिखे, मंगल दिखे। चक्षुभ्याम यद्दृश्यते अर्थात गणित द्वारा
मध्यम ग्रह साधितः, चक्षुभ्याम स्पष्ट ग्रह साधितः। अर्थात चक्षुभ्याम यद् दृश्यते स एव स्पष्ट ग्रह। सूर्यस्य चक्षुभ्याम दर्शनेन स्पष्ट सूर्यस्य स्पष्टा स्थितिः भवति। अयि भो मित्राणि, अद्य चंद्र उपासनायाः कृते महत्वपूर्ण दिवसः वर्तते। किमर्थम् अद्य? यतोहि यदा सप्तमी तिथि समाप्तिं याति, अष्टमी तिथेः मध्य मध्य स्थिति यदि भवति चेत्, प्रायः मध्य स्थिति समीपे एव चंद्रः, अर्थात अष्टमी तिथेः मध्यभागः भवति चंद्र उपासनायाः कृते उत्तम समयः। इतोपि शुक्ल कृष्ण पक्षस्य अनयोः पक्षयोः अष्टमी तिथेः मध्यः स्थिति यदा भवति, तस्मिन् समये चंद्रस्य उपासना कर्तव्या। चंद्रस्य संबंधी दान इत्यादीनां कृते समुचितं समयम्। किमर्थम्? यतोहि पितॄणां कृते अयम् अवसरः। पितॄणां कृते अयम् अवसरः दिनारम्भरात्र्यारम्भ कृते भवति। पितॄणां दिनं कदा, रात्रि कदा इत्यस्मिन् विषये अपि किञ्चित् वक्तव्यं वर्तते प्रसङ्गेऽस्मिन्। यतोहि स्पष्टग्रहाः कथं स्पष्टग्रहाः भवन्ति, यदि तस्य प्रभावः अनुभूयते चेत, दृश्यते चेत, तदा अरे भैया हमको पता हो इसकी जरूरत क्या होगी, तब ना स्पष्ट ग्रह करेंगे हम। क्या जरूरत है इनकी, क्यों सूर्य साधे, क्यों चंद्र साधे? जब इनकी आवश्यकता लगती है तो आविष्कार हो जाता है। तो आवश्यकता बता रहा हूं क्या है इनकी। देवाना पितॄणां कृते दिनं रात्रिश्च भवति। पितॄणां कृते दिनमपि भवति, रात्रि अपि भवति। पितॄणां कृते दिनमानं, रात्रिमानं भवत्येव। पितॄणां कृते दिनमानं कदा, पितॄणां कृते दिन कदा, पितॄणां कृते रात्रि कदा? पितॄणां कृते दिनं भवति, पितॄणां कृते रात्रि भवति। सर्वादौ पितॄणां अहोरात्रं पश्यतु। अमान्तादमान्तं यावत् चान्द्रमासः, अमान्तादमान्तं यावत् चान्द्रमासः, चांद्रमासः एव पितॄणां कृते अहोरात्रम्। भैया पितरों के लिए जो चंद्रमा का महीना है, शुक्ल पक्ष प्रतिपदा से अमावस्या तक, ये पितरों का महीना है, एक अहोरात्र है, एक दिन रात है। इत्युक्ते पितॄणां कृते पंचदश दिवसानां दिनं, पंचदश दिवसानां रात्रिश्च भवति। शुक्ल पक्षः पितॄणां कृते रात्रि, शुक्ल पक्षः पितॄणां कृते रात्रि। राकेश जी, ध्यानं कुत्र अस्ति? अरे यन्त्रे, मोबाइल यन्त्रे पश्यन्तु भो, इतस्ततः किं पश्यति? तर्हि किं, पुनः एकवारं वदामि, पितॄणां कृते दिनं भवति, पितॄणां कृते दिनं भवति। कदा दिनं भवति? यदा शुक्ल कृष्णपक्षः पितॄणां दिनं, कृष्णपक्षः पितॄणां कृते रात्रि। पुनः एकवारं, शुक्ल पक्षः पितॄणां कृते रात्रि, कृष्ण पक्षः पितॄणां कृते दिनम्। अनेनैव कारणेन मध्याह्नकाले, अमायां मध्याह्नकाले पितॄणां कृते भोजनं, जप तप दानादिकं कर्तव्यम्। पितॄणां कृते किं? पितॄणां कृते मध्याह्नं कदा, रात्रि कदा? पितॄणां कृते यः शुक्ल पक्षः अस्ति, पितॄणां कृते दिनं वा रात्रि। अरे सौरभ जी, उच्यताम्, अनम्यूट कृत्वा वदतु। हाँ वदतु। अरे शुक्ल पक्ष पितरों की रात्रि है। अस्तु,
धन्यवाद। शुक्ल पक्ष पितॄणां कृते रात्रि, कृष्ण पक्ष पितॄणां कृते दिनम, तदा रात्रि आरंभ कदा। अरे रात्रि तो पता चल गई, रात्रि आरंभ भी कहीं से होती है। प्रायः इति अनुमीयते शुक्ल पक्षस्य प्रतिपदात् आरभ्यते। तथा नास्ति, तथा नास्ति, तथा नास्ति। तत्तत् कारणमस्ति। शुक्ल पक्षस्य, ध्यानेन श्रोतव्यम्, शुक्ल पक्षस्य, सोमवीर जी ज्यादा ठंड लग रही है लगता है। शुक्ल पक्ष पितरों के लिए रात है और कृष्ण पक्ष पितरों के लिए दिन है। अब दिन का आरंभ कब होगा, रात का आरंभ कब होगा? पहले दिन आरंभ सुनिए। उत्तर भारते आदौ कृष्ण पक्षः पश्चात् शुक्ल पक्षः भवति उत्तर भारते। दक्षिण भारते यथा अमान्तादमान्तं यावत् चान्द्रमासः इति दक्षिण भारते अनुमीयते। हाँ जी, माधवन महोदयः, तत्र केरले अपि तद्वदेव अस्ति वा अन्यथा अन्यत्? तदेव तदेव एवमेव। तद् तर्हि अत्र उत्तर भारते आदिमे कृष्णपक्षः, तत्पश्चात् शुक्ल पक्षः। आदिमे शुक्ल पक्षः, पश्चात् कृष्ण पक्षः दक्षिण भारते। अत्र आदिमे कृष्ण पक्षः, तत्पश्चात् शुक्ल पक्षः। तद्वतेव अत्र अनुपाल्यते। यदा अष्टमी तिथेः मध्यभागः भवति, 7.5 गतम्, 7.5 गतम्, कृष्ण पक्षस्य 7.5 सार्धसप्ततिथि गताः, तदा यः कालः भवति सः कालः भवति दिनारंभ कालः। अरे भैया, सूर्योदय हो रहा है, पितरों का सूर्योदय हो रहा है, शुक्ल पक्ष की सप्तमी है तो सूर्योदय हो रहा है। तदा मध्याह्न कदा? मध्याह्न कदा? अमायाम मध्याह्नम। अमायाम मध्याह्न। मध्याह्न हुआ अमावस्या में, दिनारंभ हुआ कृष्ण पक्ष की अष्टमी के मिड में, मध्य में, और मध्याह्न हुआ अमावस्या। सूर्यास्तम कदा भवति? पितॄणां कृते सूर्यास्तम कदा भवति? पितॄणां कृते सूर्यास्तम भवति यदा, यदा पितॄणां कृते सूर्यास्तम यदा भवति, कदा भवति? यदा शुक्ल पक्षस्य सप्तमी तिथेः अर्धभाग, कृष्ण शुक्ल पक्षस्य अष्टमी तिथेः अर्धभागम गतम। 7.5 जब बीत जाएंगी तब तब क्या होगा? दिन खत्म हो जाएगा, अर्थात सूर्यास्त हो जाएगा। अब ध्यान से सुनिए, पूछूंगा भी। अब क्या है कि शुक्ल पक्ष और कृष्ण पक्ष, शुक्ल पक्ष पितरों के लिए रात है, कृष्ण पक्ष दिन है, तो पहले दिन होगा कि रात? बोलिए बोलिए। दिन होगा। दिन होगा। अब जब सृष्टि का आरंभ हुआ, यदा सृष्टि आदौ आसीत् तस्मिन् समये सर्वे ग्रहा मेषादौ बिंदु एव, तो अब अतः तस्मिन् समये मध्याह्नं पितॄणां कृते मध्याह्नं, पितॄणां कृते मध्याह्नम् आसीत्, मध्याह्नं ठीक। पितॄणां कृते मध्याह्नं तस्मिन् दिने। यतो हि सूर्यस्य मेषसंक्रांति आरब्धा, चन्द्रस्य अपि तत्रैव स्थितिः स्यात्, तथा चैत्र शुक्ल प्रतिपदा अपि जातं तस्मिन् दिने। सृष्ट्यादौ चैत्र शुक्ल प्रतिपदा अपि जाता,
अमान्तपि तत्र तस्मिन् समये जातम्। अमान्तस्य लक्षणं भवति, अर्थात् शुक्लपक्षस्य प्रतिपदा। अमांत नाम शुक्ल पक्ष से प्रतिपदा। शुक्ल पक्ष की प्रतिपदा हो रही है क्योंकि अमांत हो रहा है वहां, क्योंकि सूर्य और चंद्रमा एक ही अंश कला विकला पे होंगे तो अमावस्या खत्म होगी। अमावस्या खत्म और प्रतिपदा प्रारंभ। अमांत प्रतिपदादौ अनयोः ऐक्यम। अरे जब अमांत खत्म नहीं, अमांत होगी नहीं तो प्रतिपदा कैसे प्रारंभ होगी? वह पॉइंट जो अमांत भी कहा जाए और शुक्ल पक्ष की प्रतिपदा भी कही जाए, उसी को क्या कहेंगे? उसी को हम कहते हैं, उसी को हम कहते हैं, क्या कहते हैं? उसी को कहते हैं अमांत। उसी को शुक्ल मध्याह्न। प्रतिपदा कहते हैं। शुक्ल प्रतिपदादौ, शुक्ल प्रतिपदादौ किम? शुक्ल प्रतिपदादौ किम अस्ति? तत्र तस्मिन् समये सृष्ट्यारम्भः जाता। तस्मिन् समये सृष्ट्यारम्भः जाता। अत्र पितॄणां कृते दिनं कदा भवति? पितॄणां कृते दिनं भवति, दिनं भवति कृष्णपक्षस्य सप्तमी तिथेः अष्टमी तिथेः अर्धभागात् आरभ्य पितॄणां कृते दिनम् आरभ्यते। अमावास्या तिथि पितॄणां कृते मध्याह्नं, सूर्य पितॄणां कृते दिनान्तं भवति शुक्ल पक्षस्य अष्टमी तिथेः प्रारंभिक मध्यभागः। मध्यभागः यदा भवति 7.5 यदा व्यतीतमस्ति शुक्ल पक्षस्य, तदा रात्रि कदा आरब्धा? अरे दिनांत ही रात्यारंभ है, दिनांत ही रात्यारंभ है। दिनांत यह भवति तदेव किं भवति? रात्यारंभ। जब क्या हुआ, एक व्यक्ति हाथ में लोहे का चाबुक लेकर, हस्ते लोह चाबुकम धृत्वा एकस्मिन् स्थाने गोवत्सः गोदुग्धं पिबति। एकस्मिन् स्थाने गोवत्सः गोदुग्धं पिबति। तर्हि यः दुष्टः, एकः खलः हस्ते लोह चाबुकं धृत्वा तत्र तं प्रति गो प्रति चाबुकेन ताडयति। तर्हि तत्रैव कश्चन राजा, तस्मिन् समये कश्चन राजा तत्र आगतः। स राजा आसीत् परीक्षित राजा। राजा परीक्षितः पश्यति, एषः लुण्ठकः, एषः दुष्टः किमर्थं हस्ते लोह चाबुकं धृत्वा गोवत्सः यदा दुग्धं पिबति तस्य उपरि प्रहारं करोति, किमर्थं हस्ते खड्गमपि धारयति, किमर्थम् एषः लुण्ठकः एवं करोति, तं प्रति क्रुद्धयति। राजा परीक्षितः क्रुद्धयति, भवान् न जानाति कस्य राज्यः एतत्, कस्य राज्य वर्तते? एषः मम राज्य, परीक्षितस्य राज्य। केवलम् अत्र सत्यमेव करोतु, अन्यथा किमपि मा भवेत् इति मम राज्यं वर्तते। अतः तर्हि भवान् गच्छतु। तदा कृताञ्जलिं कृत्वा सः खलः दुष्टः वदति, भगवन् मम कालः आगतः, भगवन् मम कालः आगतः। भवतः कालः आगतः? भवान् कः? अहं कलियुगस्मि, मम कालः आगतः। तेनैव अहम् आगच्छामि इत्यस्य सूचना एषा, अहम् आगतः इत्यस्य सूचना वर्तते एषा। पापाचारस्य आरम्भः यदा भवति तदा कलियुगारम्भः।
कालस्य एवमेव दिनान्तं यदा भवति तदेव रात्र्यारम्भः। यदा यदा सत्यस्य समाप्तिर्यत्र भवति तत्रैव रात्रि। अरे कहते हैं ये तो रात है भाई, उन लोगों के लिए तो रात ही है जो लोग सोए हुए हैं, चाहे वो दिन हो या रात हो, सोने और जागने। भगवान श्री कृष्ण वदति अर्जुनं प्रति, ये सत्यनिष्ठाः कर्तव्यनिष्ठा वर्तन्ते ते तदा शयनं कुर्वन्ति यदा सामान्यजनाः शयनं न कुर्वन्ति। ये जनाः यदा शयनं कुर्वन्ति, सज्जनाः विशिष्टाः जनाः कर्तव्यनिष्ठाः यदा शयनं करोति तदा सामान्यजनाः न कुर्वन्ति। न कुर्वन्ति। ते कर्तव्यनिष्ठाः सज्जनाः विशिष्टाः यदा कार्यं कुर्वन्ति तदा तस्मिन् समये ते अन्ये सामान्यजनाः शयनं कुर्वन्ति। सामान्य तत्र वदने कदाचित् क्लेशः अनुभूयते। ये कर्तव्यनिष्ठा न सन्ति, अकर्तव्यनिष्ठाः खलाः अकर्मण्याः, अकर्मण्य वस्तुतः कोऽपि न भवति, परंतु यद करणीयं तद न करोति तदा अकर्मण्य एव। अरे कक्षा में आगे हमको पढ़ना चाहिए, सुनना चाहिए, नहीं सुन रहे हैं तो इसका मतलब अकर्मण्य है। बिल्कुल मेरुदंड तना रहना चाहिए, बिल्कुल आंख ऐसे तनतनाती हुई देखें विषय को, एक एक मुद्रा हमारी। अब राकेश जी ऐसे लग रहा है जैसे सो ही जाएंगे, तो कैसे? अत्र किम किमस्ति? अत्र अस्ति, क्या कह रहे थे? दिनारम्भः राश्याम्। दिनान्तं यदा भवति तदेव रात्र्यारम्भः। पितॄणां दिनान्तं कदा भवति? शुक्लपक्षस्य अष्टमी तिथेः मध्यभागः यदा गतः तदा किं भवति? तस्य समाप्ति, दिनस्य समाप्ति। रात्र्यारम्भः कदा? कृष्णपक्षस्य शुक्लपक्षस्य अष्टमी तिथेः मध्यभागा आरभ्य सप्तमी तिथेः अष्टमी तिथेः प्राग अष्टभागं यावत्, अष्टमी तिथेः प्राग मध्यभागं यावत् भवति पितॄणां कृते रात्र्यारम्भः भवति। कदा? यदा अष्टमी तिथेः शुक्लपक्षस्य अष्टमी तिथेः मध्यभागात् पितॄणां कृते रात्र्यारम्भः। पितॄणां कृते मध्यरात्रि कदा? मध्यरात्रि भवति कदा भवति मध्यरात्रि? यदा पूर्णिमा भवति। यदा पूर्णिमा भवति तदा मध्यरात्रि। यदि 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 किं भवति? यदि शुक्लपक्षस्य कृष्णपक्षस्य अष्टमी तिथेः मध्यभागः आगतः तदा तस्मिन् समये किं भवति? पितॄणां कृते रात्रि समाप्ति दिनारम्भस्य भवति। एवमेव प्रकारेण पितॄणां कृते यदि 4 दिवसाः प्रत्येकस्मिन् मासे विशिष्टाः, अमायां मध्याह्नं भवति पितॄणां कृते। यदि पितॄणां कृते किमपि दातव्यं वर्तते तदा मध्याह्ने दातव्यम्। यदि पितॄणां कृते वस्त्रादिकं दातव्यम्, ऊर्ण वस्त्रादिकम्, अभी गर्म वस्त्रों का समय आ गया है, ठंड है, तदा रात्रौ दातव्यं। मध्यरात्रौ ये मध्यरात्रौ गच्छन्ति मार्गे पश्यन्ति येषां पार्श्वे ऊर्णवस्त्रं नास्ति तेषां कृते ददाति, ते पितॄणां कृते प्रसन्नतां प्राप्नुवन्ति, तेषां गृहे सुख समृद्धि भवत्येव इति चन्द्रस्य प्रत्यक्ष प्रभावः। चन्द्रस्य प्रत्यक्ष प्रभावेन एव चन्द्रः अपि साक्षी भवति। साक्षीभूतः चन्द्रः, प्रत्यक्षत्वेन सामान्यत्वेन तस्य दर्शनं भवति। अतः 4 दिवसाः प्रत्येकस्मिन् मासे पितॄणां कृते विशिष्टाः दिवसाः। वस्तुतः सर्वे दिवसाः विशिष्टा एव, परन्तु विशेषेण अपि तेषु दिवसेषु अपि विशेषः अस्ति। 4 दिवसाः।
अत्र किमस्ति, सूर्यचन्द्रस्य प्रभावादिष्टः, एवमेव सूर्यस्य सूर्योदयं भवति तदा एतस्मिन् विषये सारावल्यां कल्याणवर्मणा लिखितं मंगलाचरणे, यस्योदये जगदिदं प्रतिबोधमेति, यस्योदये जगदिदं प्रतिबोधमेति, मध्यस्थिते परसर्ति प्रकृति क्रियासु, अस्तं गते स्वपिति चोच्छवसिदैकमात्रं, भावचर्ये सजयति प्रकट प्रभावः। यस्य उदये, जिसका उदय होगा, सूर्य भगवान यदा आगच्छति, सूर्यस्य दर्शनं यदा भवति, यतो हि दिनस्य लक्षणं किं, दिनं दिनेशस्य दर्शने सति, यदा दिनेशस्य दर्शनं भवति, सूर्यस्य दर्शनं यदा भवति, तदेव सूर्योदयः। सूर्योदयः। सूर्ये जगदि इदं जगत्, यस्योदये जगदिदं प्रतिबोधमेति, प्रतिबोधम एति, बोधम प्रति गच्छति। अरे जाग गए हैं, अब कुछ करना है। माँ तेरे जो अंग कटे हैं उन्हें फिर से मिला देंगे, अब जाग उठे हैं हम, कुछ करके दिखा देंगे। अब जाग गए हैं भाई, जाग गए हैं। अखंड भारत की संकल्पना है, अस्माकं संकल्पना अखंड भारत से संकल्पना। अनेनैव किं भवति, सूर्य यदा उदयं भवति तदेव अस्माकं मनसि जागृति आयाति। यस्योदये जगदिदं प्रतिबोधमेति, प्रतिबोधं प्रति गच्छामः। मध्ये स्थिते परसर्ति प्रकृति क्रियासु, यदा मध्ये गच्छति सूर्य, मध्ये नाम मध्ये स्थानद्वयम् अस्ति। मध्ये रूढ संज्ञा वर्तते, दशम भावस्य आकाशस्य मध्ये संज्ञा। यदा सूर्य आकाशे गच्छति, अर्थात शिरसि दक्षिणे वामे वा शिरसि उपरि यदि सूर्य स्यात्, शिरसि साक्षात् उपरि यदि सूर्य स्यात्, तदा मध्ये गच्छति। तस्मिन् काले अभिजित मुहूर्तः, अभिजित कालः, माधवन महोदयः श्रोतव्यम्। यदि मध्याह्न काल कः, मध्याह्न काल भवति यदा सूर्य शिरसि उपरि वर्तते, तस्मिन् समये मध्याह्न कालः। तस्मिन्नेव काले अभिजित मुहूर्तम् इति निर्दिश्यते। मध्याह्न कालात् प्रायः 24 निमेषाः प्राक्, तावदेव पश्चात् 48 मिनिट् का प्रायः इति मन्ये, तथा अधिकं न्यूनं वा भवितुमर्हन्ति। तर्हि तावदमानं भवति अभिजित मुहूर्तस्य। तस्मिन् काले किमपि भवेत्, सर्वमेव कर्तव्यं, सर्वाणि कार्याणि तस्मिन् समये सिद्धिदा। अरे भैया, कुछ भी सिद्धि प्राप्त करनी है तो कौन सा समय चुनना है, मुहूर्त हो या ना हो, अभिजित में कर दीजिए, अभिजित में मुहूर्त है ही। परंतु तस्मिन् दिने तस्मिन् काले एक वासरः वर्तते, यस्मिन् वासरे कदाचित् केचन न कुर्वन्ति। तस्मिन् दिने बुद्धवासरः लिखतु टिप्पणी पुस्तिकायां, माधवन महोदय, फलिताय उपयोगी, व्यवहारिक उपयोगी वर्तते। बुद्धवासरः, तस्मिन् दिने यदा अभिजित मुहूर्त कालः, तस्मिन् काले एव राहु कालः। अरे भैया, राहु काल भी और अभिजित काल भी दोनों मिल गए तो फिर उसमें थोड़ा सा अशुभता की सूचना दिखती है। अतः केचन विशिष्टाः एतस्मिन् विषये तत्र तथा न कुर्वन्ति, परन्तु तत्र विप्रतिपत्ति वर्तते। अरे सूर्य को राहु दोष कैसे लगाएगा? लेकिन केचन वदन्ति, अरे राहु तो ऐसा दोष लगाता है कि सूर्य का पूरा ग्रहण हो जाता है। जब सूर्य का पूरा ग्रहण हो जाएगा तो काहे बुधवार को, यानी अभिजित मुहूर्त, इसीलिए बुधवार को छोड़ना होगा। कहीं ना कहीं परिहार है। बुधवासरे अभिजित मुहूर्ते तर्हि सूर्य यदा मध्ये गच्छति, मध्ये स्थिते परसर्ति प्रकृति क्रियासु संलग्नाः भवन्ति जनाः। यदा मध्ये गच्छति चेत्, यतो हि ब्रह्मरन्ध्रम् अत्र वर्तते, ब्रह्मरन्ध्रे सूर्यः अस्ति चेत् तदा किमपि अन्वेषणात्मक अस्माकं बुद्धिः वर्तते, डिस्कवरी तत्र भवति।
अरे कुछ खोज हो सकती है, कुछ आविष्कार हो सकता है उस समय में, इसलिए मध्याह्न काल अपेक्षित। इतोपि मध्ये मध्य इत्यस्य स्थानद्वयमस्ति। वस्तुतः मध्य शब्द रूढवत् भवति दशम लग्नस्य कृते, परन्तु यत्र मध्यरात्रि यदा भवति, मध्यरात्रि तस्मिन् विषये अग्रे वदामि। अत्र सूर्यस्य दर्शनेन उदय यदा भवति, सूर्य वज्रासन पे बैठो, उठो मारो। सूर्यस्य उदय यदा भवति, सूर्यस्य उदय यदा भवति तदा प्रतिबोधम एति, प्रतिबोधयति जनाः। यदा मध्ये गच्छति तदा प्रकृति क्रियासु संलग्ना भवन्ति, सर्वे प्रकृति क्रियासु संलग्नाः। मध्ये स्थिते परसति प्रकृतिया क्रियासु अस्तं गते स्वपिति चोच्छ्वसितैकमात्रम्। यदा अस्तं गतांग जाति तदा शयन मुद्रायां सर्वे गम्यमानाः भवन्ति। भावतर्ये स जयति प्रकट प्रभावः। एते प्रकट प्रभावाः दृश्यन्ते। वस्तुतः मध्यरात्रौ अपि सूर्यस्य स्थितिः कुत्र, यथा मूलाधारचक्रम् अस्माकं भवति, अतः निशीथकाली संध्या केचन कुर्वन्ति। सिद्धिदा सा संध्या सिद्धिदा। मूलाधार चक्रे यदा सूर्य अस्ति, अरे सूर्य मध्यरात्रि में बिल्कुल आपका मेरुदंड, जहां मेरुदंड का मिलता है वहां पे आ जाएंगे सूर्य भगवान, बिल्कुल नीचे मूलाधार चक्र जहां है उसके नीचे होंगे। अतः तस्मिन् समय विशिष्टा सिद्धि केचन प्राप्नुवन्ति। अदिश्य अदिश्य सिद्धि दा स कालः गुप्त सिद्धिदा कृते उपयुक्तम्। एते, परंतु तस्मिन् समय सूर्यस्य दर्शनं न भवति, अतः सा प्रभावः प्रत्यक्षतां न याति। भैया दिखता नहीं है तो कैसे मानेंगे, मत मानिए, तो तीन ही मानिए। अतः तर्यः प्रभावा एव स्वीक्रियन्ते, प्रत्यक्ष प्रभावाः उदयकाले, मध्यकाले सूर्य, अस्तकाले। एते तर्यः प्रभावाः भवन्ति। अनेनैव सूर्यस्य अपि दर्शनं भवेत्, सूर्यस्य अपि दर्शनं भवेत्। अतः किमर्थं ग्रहाणां स्पष्टीकरण प्रतिक्रिया अस्माभिः ज्ञायते, यतो हि सूर्यस्य चन्द्रस्य अनयोः आधारेण तिथिः भवन्ति। सूर्य यदा गच्छति तदा सौरदिनं सौरमासः, यदा चन्द्रः गच्छति तयोः चलनेन, तयोः अन्तरेण प्रत्येक द्वादश अंशान्तरेण तिथयः भवन्ति। अतः तिथि इत्यस्य आधारः सूर्यचन्द्रश्च। तेनैव कारणेन अनयोः प्रत्यक्ष दर्शनं भवत्येव। एतेषां तु स्पष्टीकरण प्रक्रिया तो कर्तव्या एव। अरे प्रत्यक्ष प्रभाव है तो देखना ही पड़ेगा इनको, नहीं देखोगे तो कैसे होगा। चंद्रमा के आते ही ठंड हो जाती है, रात को संभाल लिया चंद्रमा ने, बोला भैया हमारा राज है, रात है ये, रात है तो चंद्रमा का राज है। ठंड, हिम रश्मि, हिम द्युति, हिम शीत द्युति, शीत रश्मि करः चंद्रः। अतः रात्रौ तस्य प्रभावः, सूर्य से प्रभाव यहाँ नहीं चलेगी आपकी, सूर्य हो तो ठीक है, रात में नहीं चलेगी। अत्र अस्माकं प्रभावः 280 डिग्री -280 डिग्री तत्र सूर्य चंद्रस्य तापमानं वर्तते 280 डिग्री तत्र चंद्रस्य तापमानं तद्वतेव। अस्तु, रात्रौ चंद्रस्य प्रभावः, दिने सूर्यस्य प्रभावः। रात्रौ चंद्रस्य प्रभावः, दिने सूर्यस्य प्रभावः। अनेन किं ज्ञायते, सूर्य आत्मकारकः, आत्मा कर्मसु आत्मनि आत्मभूतं भूत्वा एव कार्याणि कुरु, ब्रह्मवेता भूत्वा एव कार्याणि कुरु। रात्रौ भावात्मकं कार्यं कुरु, शयनं कुरु वा अन्यत् किमपि भावनात्मकं यद् वर्तते, संगीतादीनाम् अभ्यासः रात्रौ एव भवति। आर्टिस्ट् ये भवन्ति, कलाकार ये भवन्ति,
विद्यायाः अभ्यासं ये कुर्वन्ति चतुर्षष्ठी कलाः भवन्ति तेषाम् अभ्यासः रात्रौ एव प्रायः कुर्वन्ति क्योंकि भावनाओं से निकलेगा सुर ऐसे निकल ही नहीं सकता भावनाएं कविताएं पेंटिंग जितना कलाकार है नाटक ये सारी चीजें रात में ही निकलेगी ये तो ही रात ही चंद्र से प्रभाव रिपुदमन जी वदति यथा अमरावती गुहायाः सम्मुखे कपोतः कपोती च कथां श्रावयति अस्मिन् प्रकोष्ठे अपि तद्वदेव अस्मिन् यत्र अहम् उपविश्य सूर्य सिद्धान्तस्य अध्ययनम् अस्माभिः क्रियते अस्मिन्नेव प्रकोष्ठे कपोतः कपोती च आदिनम् अत्र आगत्य कथां श्रावयति सूर्य सिद्धान्तस्य अध्ययनं कुर्वन्ति एते कर्मठाः कर्तव्यनिष्ठाः एनं दृष्ट्वा एव अस्माकं प्रेरकाः एते भवितुमर्हन्ति तद्वतेव आदिनं यदा कक्षा आरम्भं भवति तस्मिन् काले साक्षात् आगच्छति कक्षा समाप्तिः यदा भवति ततः पश्चात् एव गच्छन्ति अत्र पुनः एकवारं सूर्यचन्द्रयोः प्रत्यक्ष प्रभावः कथं ज्ञायते चक्षुभ्यामेव चक्षुभ्याम अनुभूति द्वारा एव तस्य ज्ञानं भवति भैया फीलिंग से भी पता चला देखने से भी पता चला दोनों बात है शस्त्रे शास्त्रे च कौशलम शस्त्रे शास्त्रे च कौशलम परशुराम जी ने कहा शस्त्रम किमस्ति शास्त्रे सूर्य सिद्धान्ते यद लिखितम आहर्गण अनुपातेन यः आगतः स मध्यम ग्रह परंतु शास्त्रम कदा भवति शस्त्रम शास्त्रम कदा यदि आकाशेन सह यदि संबंधः क्रियते चेत् तदा शास्त्रम भवति ओहो मेषराशौ दर्शन से गणित द्वारा मया प्राप्तः हाँ जी मेषराशौ दर्शन से मया सूर्यः प्राप्तः गणित द्वारा परंतु एषः सूर्यः चक्षुभ्यां दर्शनेन मेषराशौ 15 अंशे अतः 5 अंशानाम् अन्तरं 5 अंशाः अधिकाः चक्षुभ्यां दर्शनेन 5 अंशाः अधिकाः एषः एव ग्रहः स्पष्ट ग्रहः भवति एषः एव ग्रहः स्पष्ट ग्रहः अस्ति अतः किं कर्तव्यं तदा मध्यम ग्रहे 5 अंशाः योज्यन्ते तदा किं भवति स्पष्ट ग्रहः भवति तदा किं भवति गणितद्वारापि तस्य सिद्धि गणितद्वारापि सिद्धिः भवति चक्षुभ्यामपि सिद्धिः भवति अतः स्पष्ट ग्रह इत्यस्य लक्षणं किं टिप्पणी पुस्तिकायां लेखितुं शक्यते दिग्गणितज्ञ ग्रह नाम स्पष्ट ग्रह दिग् दर्शनेन चक्षुभ्यां दर्शनेन गणित द्वारा अनयोः ऐक्यं दिग्गणितज्ञ ग्रह नाम स्पष्ट ग्रह इति अतः स्पष्टाधिकारे अस्माभिः गणित द्वारा एतस्य स्पष्ट ग्रहस्य साधनं क्रियते अत्र तस्मिन् प्रसंगे मध्यम स्पष्ट ग्रहोः अंतरं भवति तद अंतरं भवति फलं तस्य नाम भवति फलं भवति फलं मध्यम स्पष्ट ग्रहोः अंतरं नाम फलं मध्यम ग्रह यः अस्ति स्पष्ट ग्रह यः अस्ति अनयोः अंतरं भवति मध्यम ग्रह तस्य संज्ञा यदा मध्यम ग्रह अस्माभिः क्षमामि मंदफलं फलं पुनः एकवारं वदतु महोदय जी वदामि पुनः वदामि मध्यम ग्रह स्पष्ट ग्रह अनयोः अंतरं भवति फलं यदि तद् फलं मंदप्रतिवित्ते भवति ध्यानेन श्रोतव्यं फलं द्विधा मंदफलं शीघ्रफलं च मध्यम ग्रह स्पष्ट ग्रह अनयोः अंतरं भवति फलं द्विधा मध्यम ग्रह स्पष्ट ग्रह मध्यम ग्रह भवति स्पष्ट ग्रह भवति मध्यम स्पष्टश्च क्षमामि तर्हि एकवारं क्षणैवेक
अत्र किमस्ति? मध्यम स्पष्टग्रह्यो अन्तरं नाम फलम, फलं फलम विविधः। द्विविधम, मंदफलम शीघ्रफलं च। मध्यम स्पष्टग्रह्योः अन्तरं नाम फलम, फलम द्विविधम, मंदफलम शीघ्रफलं च। मंदफलम किं भवति? मंदप्रतिवित्ते, मंदप्रतिवित्ते मध्यमग्रहः स्पष्टग्रह्यो अन्तरम्। अन्तरम्। मंदप्रतिवित्ते मध्यमग्रहः स्पष्टग्रह्यो अन्तरम् नाम मंदफलम्। शीघ्रप्रतिवित्ते, शीघ्रप्रतिवित्ते मध्यमग्रहः स्पष्टग्रह्यो अन्तरं भवति शीघ्रफलम्। अनेन किं भवति? मंदफल शीघ्रफलयोः ज्ञानं भवति। अनयोः शीघ्रफल मंदफलयोः ज्ञानं भवति। तदा स्पष्टं। पुनः एकवारम्। एकवारम्। मध्यमग्रहः स्पष्टग्रह्यो अन्तरं भवति फलं, फलं द्विविधं, फलं द्विविधं, मंदफलं शीघ्रफलं चेति। शीघ्रफलं चेत्। मंदफलं कदा? मंदप्रतिवित्ते मध्यमग्रहः स्पष्टग्रह्यो अन्तरं भवति मंदफलम्। शीघ्रप्रतिवित्ते स्पष्टग्रहः मध्यमग्रह्यो अन्तरं भवति शीघ्रफलम्। तदा यदि मध्यमग्रहः स्पष्टग्रह्योः अन्तरं नास्ति, सा स्थितिः का? यदि ग्रहस्य उच्चः यः अस्ति, ध्यानेन श्रोतव्यम्। यथा सूर्यस्य मिथुन राशौ सप्तदश अंशे सूर्यस्य उच्चः, मिथुन राशौ अष्टादश अंशे, सप्तदश अंशात् अधिकम् अस्ति, यतः अष्टादश अंशे इति मन्ये। मिथुन राशौ अष्टादश अंशे सूर्यस्य उच्चः। यदि सूर्यस्य उच्चः तत्र भवति मिथुन राशौ अष्टादश अंशे, यदि तद्वत् एव मध्यम ग्रह आयाति गणित द्वारा, जो हमने गणित से निकाला है मध्यम ग्रह सूर्य, यदि वो भी उसी राशि अंश कला विकला पे आ जाए, तो मध्यम ग्रह उच्च अनयोः अन्तरं नास्ति। तदा मध्यम ग्रह एव स्पष्ट ग्रह भवति। तदा मध्यम ग्रह एव स्पष्ट ग्रह। तदा फलस्य अभावः, फलस्य अभावः। फलं, फलं किं भवति? मध्यम ग्रह स्पष्ट ग्रह्योः अन्तरं नाम फलम्, फलं द्विविधं। मंदप्रतिवित्ते मध्यम ग्रह स्पष्ट ग्रह्योः अन्तरं भवति मंदफलम्। शीघ्रप्रतिवित्ते, शीघ्रप्रतिवित्ते मध्यम ग्रह स्पष्ट ग्रह्योः अन्तरं भवति शीघ्रफलम्। तदा फलं तु अस्माभिः ज्ञातं। फलाभावः कदा? परं फलं कदा? तस्य ज्ञानं तद् सम्बन्धित मया उपस्थाप्यते। किं? पुनः एकवारं। कदा परम फलम, कदा फलाभावः? फल का अभाव कब होगा? यदा उच्चः, उच्चः यत्र उच्चः अस्ति ग्रहस्य, तत्रैव यदि तस्य मध्यम ग्रह आयाति, मध्यम ग्रह उच्चः, अन्योः साम्यम्। उच्चः अस्तर सिद्धान्तस्य यः उच्चः अस्ति तदेव गृहीतम्, फलितस्य उच्चः अत्र न गृह्यते। अरे भैया, सूर्य का मेष राशि पे 10 अंश पे है, इसका ग्रहण नहीं करना। सूर्य का, सूर्यस्य मिथुन राशौ यथा अस्माभिः गणित द्वारा प्राप्तः उत्तर सूर्यस्य उच्चः प्रायः मिथुन राशौ अष्टादश अंशे इति मन्ये। गणित द्वारा अपि तद्वदेव प्रायः प्राप्यते। मया प्रेषितं कुत्र कुत्र उच्चः अस्ति, केषां केषाम् उच्चः। तत्र उच्चः यथा अस्ति तदेव तदेव तद्वत् एव यदि मध्यम ग्रह अस्ति चेत तदा स एव स्पष्ट ग्रह, तत्र संस्काराः न क्रियन्ते। तो फिर वो ऐसे का ऐसे ले लेंगे, फलाभावः तत्र भवति। परंतु
यदा मध्यम स्पष्टगरयोः परम अंतरम भवति, पुनः एकवारं पश्यन्तु, मध्यमगरः स्पष्टगरयोः परम अंतरम यदा भवति तदा, मध्यम स्पष्टगरयोः परम अंतरम यदा भवति तदा परम मंदफल, शीघ्र प्रतिवित्ते परम शीघ्र फलम, मंद प्रतिवित्ते परम मंद फलम भवति। पुनः एक बारम, यदा मध्यम स्पष्टगरयोः परम अंतरम यदा भवति तस्यैव संज्ञा भवति परम फलम। परम फलम मध्यमगरः स्पष्टगरयोः अंतरम परम अंतरम भवति परम फलम। यदि परम फलम मंद प्रतिवित्ते अस्ति तदा तस्य नाम भवति परम मंद फलम। अर्थात मंद प्रतिवित्ते मध्यम स्पष्टगरयोः परम अंतरम नाम परम मंद फलम। एवमेव शीघ्र प्रतिवित्ते मध्यमगरः स्पष्टगरयोः परम अंतरम भवति शीघ्र परम फलम। एतस्य अन्य नाम अपि अस्ति मंदान्त्य फलज्या। मंदान्त्य फलज्या, शीघ्रान्त्य फलज्या। लिखन्तु माधवन महोदय, टिप्पणी पुस्तिकायां लिखनीयम्। मंदान्त्य फलज्या, शीघ्रान्त्य फलज्या, मंदान्त्य फलज्या, शीघ्रान्त्य फलज्या। यद् फलमस्ति तद् चापात्मकं, तस्य ज्या यदि साध्यते सा ज्या भवति, तस्यैव ज्या। यथा परम मंदफलं प्राप्तं तदा परम मंदफलेन तदा अन्त्य फलज्या भवति, मंदान्त्य फलज्या भवति। शीघ्र प्रतिवित्ते शीघ्रान्त्य फलज्या। हाँ, यदि शीघ्रान्त्य फलज्यायाः ज्ञानं भवति, अब हमको पता चल गया इतना इतना परम मंद फल है। हाँ जी, सभी देखेंगे एक बार, इतना एतावत् परम मंद फलम अस्ति, एतावत्। तदा एतावत् यदि परम मंद फलम अस्ति तदा एतस्य व्यासादेन, एतावत् व्यासार्धेन ग्रह उपरि संस्थाप्य वृत्तं क्रियते। स्पष्टं? पुनः पश्यन्तु, यदा मध्यमग्रहः स्पष्टग्रहः अस्ति, अन्योः मध्ये, अत्र मध्यमग्रहः अत्र स्पष्टग्रहः, मध्यम स्पष्टग्रहयोः परमान्तरम् एतावत् एव। यदि एतावत् परम मंदफलम् अस्ति तदा एतावत् व्यासार्धेन, एतावत् इतना ही चाप खोल लिया हमने, इतना अंतर है तो एकस्मिन् स्थाने संस्थाप्य कंपासस्य तदा वृत्तं क्रियते। फली, जॉन बाल्डन साहब की एक वो किताब है, यानी वो है फली, यू नो फली, माधवन जी, यू नो फली? नाय, वो जान बाल्डन जी। फलमस्य अस्ति इति फली इन् प्रत्ययम्। तर्हि सारः तु तद्वत् एव, सारः तु तद्वत् एव। फलेन फली, फलेन फली। जान बाल्डन महोदयः स्वभार्यायां प्रति वदति। एक आदमी अपनी पत्नी के प्रति कहता है, जान बाल्डन साहब, अब उन्हें इधर उधर घूमना है, दार्शनिक है, दार्शनिक अस्ति स खलु। सः वदति, भवान् मम फली वर्तते, भवती मम फली वर्तते। किमर्थम् अर्थं फली? यथा कंपासस्य केन्द्रं सूची यथा अस्ति, भवती सूची वर्तते मम। यत्र सूची नास्ति तदा वृत्तस्य निर्माणं कदापि न भवितुमर्हति। कंपास विना वृत्तस्य न, अतः भवती मम सूची वर्तते, तम कंपासस्य सूची वर्तते, तम आधारीकृत्य एव सर्वत्र विश्वस्य, संपूर्ण विश्वस्य भ्रमणम् अहं करोमि। अतः आधारभूतः यः विशेषः अस्ति स भवती एव। यदि भवती मम प्रति
मम प्रति यदि संकेतः न करोति, आशीर्वादं न यच्छति, कृपां न करोति, तदा कथं संपूर्ण विश्वस्य चक्रम अहम करोमि, भ्रमणं करोमि। अतः मम कृते कृते दायित्वबोधः क्रियते। एक बार युद्ध में एक राजा जा रहे थे, वो अपनी पत्नी से बहुत प्यार करते थे। जब उसकी पत्नी को पता चला कि युद्ध में जा रहे हैं और मुझे बहुत प्यार करते हैं, बार बार याद करते हैं, थोड़ी दूर जाते ही फिर आ जाते हैं, तो वह युद्ध भूमि में अपना सिर काट के भेज देती है। कहती है, ये लो, मैं तुम्हारे साथ हूं, मैं तुम्हारे साथ हूं, युद्ध लड़ो। एतावत् किम फली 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 अत्र कंपास अस्ति, कंपासस्य तावदेव तावदेव कंपास अंकन्याः। भैया पेंसिल और कंपास की नोक में उतना ही अंतर करना है। तावदेव अंतरम कर्तव्यम यथा परम फलस्य भवति। यदि परम मंद फलम भवति तदा परम मंद फल तावदेव तावदंतरम कर्तव्यम। यदि परम शीघ्र फलम अस्ति तदा तावदेव परम शीघ्र फलम कर्तव्यम। तदा तदा किं क्रियते, तदा वृत्तस्य निर्माणं क्रियते, वृत्तस्य निर्माणं क्रियते परम मंद फलस्य आधारेण। तस्य एव नाम भवति मंद नीचोच वृत्तम, शीघ्र नीचोच वृत्तम। मंद नीचोच वृत्तम, मंद शीघ्र नीचोच वृत्तम तस्य नाम भवति। तस्य मंद मंद फलस्य आधारेण मंद परिधि, शीघ्र फलस्य आधारेण शीघ्र परिधि भवति। अरे भैया, वो जो परिधि है, वो सर्कल बना है, वो सर्कल क्या है, परम मंद फल और शीघ्र परम शीघ्र फल है, उसी की सूचना वो दे रहा है। परम मंद फल के आधार पर ही वृत्त बना है वो। अब तस्य मानानि यथा भवन्ति, हाँ जी माधवन महोदय, तस्य मानानि यथा भवन्ति तानि एव अत्र ग्रन्थे उपदिष्टानि। यथा केचन कानिचन मानानि हयस्तन अस्माभिः पठितानि, पुनः एकवारं तेषां श्रवणम् अस्माभिः क्रियते, यतोहि एतेषां प्रयोगः कः इत्यस्य भूमिका एतावत्। अरे भैया, वृक्ष इतना बड़ा होता है, बीज तो इतना ही है, बीज थोड़ी ना इतना बड़ा होगा। बीज तो स्वल्पमेव, स्वल्प अक्षरमेव बीजम। मंत्र तो छोटा ही है, ओम नमः शिवाय, पंचाक्षरी मंत्र, परंतु 5 चीजें प्राप्त होंगी पंचाक्षरी से। 5 तत्व कब्जे में हैं। आकाश तत्व को ओम से काबू में करेंगे, नहीं, ओम तो सभी के लिए है। नमः शिवाय, नमः ना मा शी वा या, या। ये 5 तत्व कंट्रोल में आ जाएंगे, सब कुछ ठीक हो जाएगा। ओम नमः शिवाय मंत्रम तो सामान्यमेव, परंतु तद मंत्रमेव अस्मासु धनमपि ददाति, विद्यामपि ददाति, भार्यामपि ददाति, भर्तापि ददाति, पुत्रमपि ददाति, पुत्रीमपि ददाति। सर्वं यत्किमपि अपेक्षितं तद् सर्वाणि एव फलानि तद् तेन मन्त्रेण एव अस्माभिः प्राप्यते। अतः मन्त्रं स्वल्पमेव। अतः अत्रापि फलम् अस्ति, फलस्य आधारक अन्तरम्, अंतरम नाम मध्यम ग्रह स्पष्ट ग्रहो अंतरम। उत्तर अंतरम मंद प्रतिवित्ते शीघ्र प्रतिवित्ते शीघ्र प्रतिवित्ते शीघ्र फलम, मंद प्रतिवित्ते मंद फलम। तदा किं भवति, एतावत् मानेन, एतावत् आधारेण मंद नीचोच शीघ्र नीचोच वित्तस्य निर्माणं भवति। कदा, यदा परम फलम भवति, यदा परम फलम मंद प्रतिवित्ते भवति तदा मंदान्त फलज्यायाः व्यासार्धेन कृतं वृत्तं क्रियते, तदा मंद नीचोच वृत्तम्। एवमेव यदा परम शीघ्र फलम भवति तस्य अनुपातेन एव वृत्तं क्रियते, तदा शीघ्र नीचोच वृत्तं। तस्य या परिधि वर्तते, या परिधि वर्तते अंशात्मक परिधि, तस्य मानमत्र मंद परिधेयमानं शीघ्र परिधेयमानम् अत्र उच्यते। एक
वारं तान् सर्वान् पश्यामः। आप ग्रुप में नहीं गए तो सिद्धांत ये तो अपना दूसरा व्हाट्सएप से अत्र पश्यन्तु। रवे मंद परिध्यंशाः मनवः शीतगोददाः। रवेः मंद परिध्यंशाः भवन्ति, अर्थात् यत्र अस्माभिः सद्यैव मंद नीचोच वृत्तम कथम भवति, तस्य निर्माणं कथम भवति तद अस्माभिः श्रुतम्, परंतु तस्य परिधि कियद अंशात्मकं भवति। अरे परम अंतर कितना होगा जिसके व्यासार्ध से वो परिधि बनेगी। एतावत् व्यासार्धेन परिधे निर्माणं भवति, मंद परिधे निर्माणं भवति, तद तदमानं किम् अस्ति तद विषयत्तदुच्यते। रवे मंद परिध्यंशाः मनवः। मनवः नाम चतुर्दश मनवः गेया, मनवः चतुर्दश भवन्ति, अतः मनवः अंशाः इत्युक्ते चतुर्दश अंशाः। मंद परिध्यंशाः चतुर्दश भवन्ति सूर्यस्य। टेबल मध्ये अपि पश्यन्तु, टेबल मध्ये मानं स्पष्टतया प्रदत्तं वर्तते, उपरि अपि। रवे मंद परिध्यंशाः मनवः शीतगोददा। शीतगो नाम शीतः, गः नाम रश्मि, गः नाम मयूखः, गः नाम किरणः, गः नाम रेज रेज। शीतगः चन्द्रः, चन्द्रस्य रदाः, रदानां दन्ता द्वात्रिंशत् दन्ताः। चन्द्रस्य मंद परिध्यंशाः भवन्ति द्वात्रिंशत् युग्मान्ते। युग्मान्ते नाम द्वितीय पदान्ते चतुर्थ पदान्ते च। द्वितीय पदान्ते अपि चतुर्दश अंशाः सूर्यस्य मंद परिध्यंशाः, चन्द्रस्य द्वात्रिंशत् अंशाः परिध्यंशाः। विष्मान्ते च, विष्मान्ते किं भवति? नख लिप्ता ऊनिताः तयो। नख नाम हस्त, द्वयोः हस्तयोः विंशति, द्वयोः हस्तयोः 10 अंगुली, 10 अंगुली नाम 10 नखाः। पादे अपि पादौ अपि 10 अंगुल्याः, अतः आहत्य हस्ते पादौ च सम्मिल्य 20 नखाः भवन्ति। अंगुलीनाम् नखाः भवन्ति, अतः नख शब्देन 20 संख्यायाः ग्रहणम्। लिप्त नाम कला, नख लिप्त इत्युक्ते 20 कला। ऊनिताः, ऊनिता नाम विशोधिता क्रियन्ते। कुतः विशोधिता? सूर्यस्य मंद परिध्यंशेषु 20 कला विशोध्यन्ते। 14 अंशे यदि 20 कला विशोध्यन्ते तदा 13 अंशाः 40 कलामानं भवति। एवमेव एवमेव मानं वर्तते चन्द्रस्य 32 अंशाः, तेषु अंशेषु 20 अंशाः विशोधनेन 31 अंशाः 40 कलामानं भवति। युग्मान्ते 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 किमस्ति?
संपदान्ते अर्थ अद्यतयः अर्थ नाम पंच अद्दीनां पर्वताः सप्त पंचसप्तति भवति भौमस्य मंदपरिध्यंशाः संपदान्ते खाग्नि खा शून्य अग्नि तीन त्रिंशत् अंशाः भवन्ति बुधस्य संपदान्ते सुराः सुरा भवति त्रयत्रिंशत् देवाः 33 कैटेगरी ऑफ द लॉर्ड्स त्रिसुराः त्रयत्रिंशत् देवाः भवन्ति अतः त्रयत्रिंशत् देवाः अत्र लिखिताः त्रयत्रिंशत् देवाः अत्र लिखिता सूर्याः सूर्याः नाम द्वादशादित्याः द्वादशादित्याः शुक्रस्य द्वादशंशाः नवार्णवः नव नाम नव अर्णवनाम महासागरः चत्वारः एकोनपञ्चाशत् शनेः मन्दपरिध्यंशाः भवन्ति संपदान्ते ओजे ओजे नाम विषम पदान्ते ओज नाम विषम विषम पदान्ते किमस्ति द्वि अगाः द्वि नाम द्वि अग नाम पर्वत अग नाम न्यतत्पुष्मास अत्र अस्ति अग नाम न गच्छति इति अगः नग नाम न गच्छति इति नगः यदि न तत्पुष्मास क्रियते तदा अग यदि न तत्पुष्मास न क्रियते तदा नग न गच्छ जो जाता नहीं है चलता नहीं है पहाड़ नहीं चलते परंतु पहले चलते थे कभी ऐसा सुनते हैं द्व्यगाः द्वि द्वि अग नाम पर्वत पर्वत नाम सप्त तदा द्विसप्तति कुजस्य द्विसप्तति विषम पदान्ते मंद परिध्यंशाः एवमेव वसु यमा वसु अष्टवसवः यम यमराज शनिश्च यमौ स्तः अतः वसु नाम अष्ट यम नाम द्वि अष्टाविंशति बुधस्य मंद परिध्यंशाः भवन्ति एवमेव रदाः रदा नाम दन्ताः द्वात्रिंशत् गुरोः द्वात्रिंशत् अंशाः मंद परिध्यंशाः भवन्ति विषम पदान्ते रुद्राः एकादश रुद्रा भवन्ति एकादश अंशाः मंद परिध्यंशाः भवन्ति विषम पदान्ते शुक्रस्य गजाब्दयः गज अष्टौ गजाः एरावतादि अष्टौ गजाः भवन्ति अब्दयः नाम महासागराः चत्वारः महासागराः अष्टचत्वारिंशत् अंशाः विषम पदान्ते शनि मन परिध्यंशाः भवन्ति एतावत् प्रकारेण मंद परिध्यंशानां ज्ञानम् अस्माभिः क्रियते एवमेव शीघ्र परिध्यंशानां मानानि अपि अग्रे वक्ष्यन्ति सूर्यचन्द्रयोः केवलं मंद परिध्यंशः भवन्ति शीघ्र परिध्यंशः न भवन्ति इति पूर्वमेव मया उपस्थापितं यतो हि सूर्यचन्द्रयोः कृते केवलं मंदफल संस्कारः न तु शीघ्रफल संस्कारः अतः अग्रे अत्र पश्यन्तु कुजादीनामतः शग्रा अत्र सूर्यादितः न मानानि न उक्तं किमर्थं यतो हि भौमादीनां मद शीघ्र परिध्यंशाः उक्ताः कुजादीनां मतः शग्रा युग्मान्ते अर्थाग्निदर्शकाः युग्मान्ते अथा संपदान्ते मानं होमस्य अत्र उच्यते अर्थ नाम अर्थ भवति पंच अग्नीनां तिस्रा अग्नि दशरथ नाम हयसन्धिने अपि मया उक्तं दशरथ अश्विनौ द्वौ स्तः देवानां वैद्यौ द्वौ स्तः एकस्य नाम अस्ति नासत्य एकस्य नाम भवति अपरस्य नाम भवति दशरथ अतः यत्र नासत्य शब्दः आयाति इत्युक्ते देवानां वैद्यः यत्र दश शब्दः आयाति तत्र देवानां वैद्यः अतः दश शब्देन अंकद्वयं स्वीक्रियते युग्मान्ते अर्थ अग्निदर्शकः गुणाग्निचन्द्राः अत्र युग्मान्ते भौमस्य मानं किमस्ति पंचत्रिंशत्याधिकद्विशतम् अंशात्मकम् अस्ति मंद परिध्यंशान् शीघ्र परिध्यंशानां मानं गुणाग्निचन्द्राः गुण सत्वरजतम त्रयः गुणाः अग्नि तिस्राग्नि जठराग्नि वड्वाग्नि दावाग्नि अतः चंद्राः चंद्र एकः
त्रयत्रिंशत्याधिक एकशतं बुधस्य शीघ्रपरिदंशा भवन्ति। खा नगाः, खा नाम शून्य, नग नाम पर्वताः सप्त, सप्तति अंशा भवन्ति। बृहस्पतेः शीघ्रपरिदंशाः द्विरस अक्षिणी, द्वि रस षड अक्षिणी नेत्र द्वे, अर्थात द्विषष्ट्याधिक द्विशतं शुक्रस्य। एवमेव गोग्न्यः, गो शब्देन ग्रहा अपि गृह्यन्ते, नवग्रहा। गो शब्देन नंदिनी आदि नवगावाः भवन्ति, तेषाम् अत्र गो शब्देन नव संख्यायाः ग्रहणम्। अतः नव अग्नेयः, तिस्रा अग्नेयः अर्थात् 39 समपदान्ते शनेः शीघ्रपरिदंशा भवन्ति। ओजान्ते नाम विश्वान्ते, प्रथमे तृतीये पादे किम किम शीघ्रपरिदंशा भवन्ति। द्वित्रियमला, यमल शब्देन द्वात्रिंशत् अधिक द्विशतं शीघ्रपरिदंशा भवन्ति। विषम पदान्ते भौमस्य द्विविश्वे, द्वि नाम द्वि विश्व शब्देन त्रयोदश संख्यायाः ग्रहणं भवति। यतो हि चतुर्दश भवन्ति भुवनानि, चतुर्दश भुवनानि भवन्ति, लोकाः भवन्ति चतुर्दश। परंतु यदा विश्वस्य, कहते हैं ना विश्व है, ये विश्व अपने अपने स्थान को छोड़कर अन्य जो स्थान है उन सबको विश्व कहा जाता है। अर्थात त्रयोदश संख्या, ये तो ही अपना को छोड़ दिया तो 13 लोक और बच गए, तो अतः विश्व शब्देन त्रयोदश संख्यायाः ग्रहणं क्रियते। अतः द्विविश्वे इत्युक्ते द्वात्रिंशत्याधिक एकशतं भवति, शीघ्रपरिदंशा भवन्ति। विषम पदान्ते यम पर्वताः, यम शब्देन द्वि, पर्वत सप्त, द्विसप्तति अंशात्मकं भवति। विषम पदान्ते बृहस्पतेः शीघ्रपरिदंशाः। खर्तु दशराः, खा शून्य, ऋतु षड, दशर अश्विनी द्वौ, अर्थात खर्तु दशराः, खा नाम शून्य, ऋतु नाम षड, दश नाम द्वि, अर्थात षष्ट्याधिक द्विशतं भवति। शुक्रस्य शीघ्रपरिदंशाः विषम पदान्ते प्रथमे तृतीये च पदान्ते। वियत वेदाः, वियत नाम आकाशः, वियत शब्द आकाशस्य पर्याय, आकाश शब्देन शून्य गृह्यते। वेदाः चत्वारः वेदाः, अर्थात 44 अंशात्मकं विषम पदान्ते शनि ग्रहस्य शीघ्रपरिदंशा भवन्ति। एवमेव प्रकारेण शीघ्रपरिदंशाः मन्दपरिदंशाः भवन्ति। एतस्य आधारेण एव अग्रे शीघ्रफलस्य मन्दफलस्य सम्यक्तया ज्ञानं भवितुमर्हति। अतः एतेषां मानानां टिप्पणीपुस्तिकायां लेखनं भवेदेव। यदि एतेषां लेखनं नास्ति चेत् तदा इतोपि सम्यक् ज्ञानं न भवति। यदा अहं कस्यापि लेखनं करोतु इति मया उच्यते तदा न्यूनतम 5 वारं लेखनीयमेव टिप्पणी पुस्तिकायां। यदि 5 वारं न लिख्यते तदा केवल जल्पनमेव करोमि। अरे भैया, ऐसा नहीं है कि केवल गप लगा रहे हैं और आए हैं समय टाइम पास कर रहे हैं। लिखेंगे 5 बार तब जाके होगा, 5 वारं तो न्यूनतम भवेदेव। अतः तथा टिप्पणी पुस्तिकायां लेखनीयम्। यदि टिप्पणी पुस्तिकायां लिख्यते चेत् तदेव तस्य सम्यक् ज्ञानं भवितुमर्हति। अत्रैव विरम्यते। एतावत् कक्षा अस्ति। दंत रदाः नाम दन्ताः, 32 दन्ताः। प्रायः 32 दन्ताः सर्वेषां न भवन्ति, दन्ताः 32। यतो हि येषां मुखे 32 दन्ताः भवन्ति तेषां वाणी सत्यताम् एव निर्वहति। मुखे प्रायः 28, 29, 30 प्रायः भवन्ति, परन्तु येषां मुखे 32 दन्ताः भवन्ति तदा तेषां वाणी सर्वदा सत्यतां याति। अतः
मित्रः गुरुवत् वर्तते सोहनलाल जी हिमाचल प्रदेशीयः। सः स्नातककक्षायां गोल्ड मेडल स्वर्णपदकं प्राप्तम्। सः तेषां मुखे 32 दन्ताः आसन्। तदा तेषां वाणी प्रायः सत्यतां याति, परन्तु सः क्रुद्धयति बहुवारं। तदा क्रुद्धं भूत्वा यदि कश्चन अपि कृते श्रापः ददाति चेत् तदा अकल्याणकारी भवति तस्य कृते। अतः सः चिकित्सकस्य पार्श्वे गत्वा एक दन्तं बहिः करोतु, तोटनं करोतु, तद् कारितम्। यतोहि तेनेव मम वाणौ मम वाण्यां संयमिता भवति, तस्य तत्र फलादेशः न्यूनतां याति। परंतु तत्र अरे भैया मन मन का निग्रह करना होगा, बुद्धि का निग्रह करना होगा, दांत का निग्रह करने से क्या होगा। परंतु तस्य प्रभाव क्रियावान भवतु, क्रियावान हुए, उसके बाद उनका ठीक चला सब। अस्तु अत्रैव विरम्यते। हरि ओम्। सहनाववतु सहनौ पुनस्तु पुनस्तु सह सह वीर्यं करवावहै वीर्यं करवावहै तेजस्विनावधीतमस्तु मा तेजस्विनामधीतमस्तु मा विद्विषावहै। विद्विषावहै। ॐ ॐ पूर्णमदः पूर्णमिदं पूर्णमिदं पूर्णात् पूर्णात् पूर्णमुदच्यते पूर्णमुदच्यते पूर्णस्य पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। पूर्णमेवावशिष्यते। ॐ शान्तिः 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 शान्तिः।